ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಈ ಮಂತ್ರ ಎಲ್ಲೂ ಸಿಗುವುದಿಲ್ಲ ಉಪನಿಷತ್ತಿನಲ್ಲಿ ಮಾತ್ರ ಈ ಮಂತ್ರ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಗಣಪತಿ ಅಥರ್ವ ಶೀರ್ಷ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಸತತವಾಗಿ ಇಪ್ಪತ್ತ ಒಂದು ದಿನಗಳ ಕಾಲ ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂಕಷ್ಟಗಳು ಮತ್ತು ವಿಘ್ನಗಳು ತುಂಬಾ ಬೇಗ ನಾಶವಾಗುತ್ತವೆ ಸಕಲ ಸಾಂಸಾರಿಕ ಸುಖಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಸಕಲ ಇಷ್ಟಾರ್ಥಗಳು ಈಡೇರುತ್ತವೆ ಮತ್ತು ನವಗ್ರಹ ದೋಷ ಪರಿಹಾರವಾಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಮಾಸಿಕ ಧರ್ಮವು ಸರಿಯಾಗಿ ಆಗದಿದ್ದರೆ ಪರಂಗಿ ಹಣ್ಣಿನ ಚಕ್ಕೆ ಮತ್ತು ಹುರುಳಿಯನ್ನು ಒಂದೂವರೆ ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿ ಈ ಕಷಾಯವನ್ನು ಕುಡಿಯುವುದರ ಜೊತೆಗೆ ಪ್ರತಿದಿನ ಐದು ಲೋಟ ನೀರನ್ನು ಕುಡಿದು ಸ್ವಲ್ಪ ಹೊಟ್ಟೆಗೆ ಸಂಬಂಧಿಸಿದ ವ್ಯಾಯಾಮವನ್ನು ಮಾಡಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಮಾಸಿಕ ಧರ್ಮ ಸರಿಯಾದ ಸಮಯಕ್ಕೆ ಆಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಗಣಪತಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति सवाग्मी अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति भवती। भवती। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति <Marvinflanzen> अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामशनं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामशनं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवती चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामशनं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवती चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वामी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वामी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिशिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान भवति अनेन गणपतिमभिशिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णन् जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिम अभिषिंचति स भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामशनं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनष्णं जपति स विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामश्नं जपति सा विद्यावान् भवति अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनष्णं जपति सा विद्यावान् भवति